अस्य श्री विघ्नेश्वर अष्टोत्तरशतनाम स्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदीन्द्रश्रीप्रदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदस्यवर्तनयः सर्वरीः प्रियः सर्वात्मकः सृष्टिकर्ता देवानीकार्चितः शिवः शुद्धिबुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशकनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदीचक्षीक्षुचापधृत् श्रीदो उत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितः श्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रामार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषः प्रियः परः स्थूलतुण्डोऽग्रणीधीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुसञ्जोतः शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसः स्वलावण्यसुधासारोजितमन्मथविग्रहः समस्तजगदाधारो माये मूषकवाहनः हृष्टस्तुतः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुः तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैर्पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते।